चरकसंहिता चिकित्सास्थानं नवमोऽध्यायः उन्मादचिकित्सितम्। अथात उन्मादचिकित्सितं व्याख्यास्यामः इति स्माह भगवानात्रेयः। बुद्धिस्मृतिज्ञानतपोनिवासः पुनर्वसुः प्राणभृतां शरण्यः। उन्मादहेत्वाकृतिभेषजानि कालेऽग्निवेशाय शशंसपृष्टः। विरुद्धदुष्टाशुचिभोजनानि प्रदर्शनं देवगुरुद्विजानाम्। उन्मादहेतुर्भयहर्षपूर्वो मनोभिघातो विषमाश्च चेष्टाः। तैरल्पसत्त्वस्य मलाः प्रदुष्टा बुद्धेर्निवासं हृदयं प्रदूष्य। श्रोतांस्यधिष्ठाय मनोवहानि प्रमोहयन्त्याशु नरस्य चेतः। धीविभ्रमः सत्त्वपरिप्लवश्च पर्याकुला दृष्टिरधीरता च। अबद्धवाक्त्वं हृदयै च शून्यं सामान्यमुन्मादगदस्य लिङ्गम्। स मूढचेता न सुखं न दुःखं नाचारधर्मौ कुत एव शान्तिम्। विन्दन्त्यपास्तस्मृतिबुद्धिसंज्ञो भ्रमत्ययै चेत इतस्ततश्च। समुद्भ्रमं बुद्धिमनः स्मृतीनामुन्मादमागन्तु निजोत्थमाहुः। तस्योद्भवं पञ्चविधं पृथक्तु वक्ष्यामि लिङ्गानि चिकित्सितैः च। रूक्षाल्पशीतान्नविरेकधातुक्षयोपवासैरनिलोऽतिवृद्धः। चिन्तादिजुष्टं हृदयं प्रदूष्य बुद्धिं स्मृतिं चाप्युपहन्ति शीघ्रम्। अस्थानहासस्मितनृत्यगीतवागङ्गविक्षेपणरोदनानि पारुष्यकार्ष्यारुणवर्णताश्च जीर्णे बलै चानिलजस्य रूपम्। अजीर्णकट्वम्लविदाह्यशीतैर्भोज्यैश्चितं पित्तमुदीर्णवेगम्। उन्मादमत्युग्रमनात्मकस्य हृदि श्रितं पूर्ववदाशु कुर्यात्। अमर्षसंरम्भविनग्नभावाः सन्तर्जनातिद्रवणौष्ण्यरोषाः। प्रच्छायशीतान्नजलाभिलाषाः पीता च भाः पित्तकृतस्य लिङ्गम्। सम्पूर्णैर्मन्दविचेष्टितस्य सोष्माकफो मर्मणि सम्प्रवृद्धः। बुद्धिं स्मृतिं चाप्युपहत्य चित्तं प्रमोहयन् संजनयेद्विकारम्। वाक्चेष्टितं मन्दमरोचकश्च नारीविविक्तप्रियतातिनिद्रा। छर्दिश्च लाला च बलै च भुङ्क्ते नखादिशौक्ल्यै च कफात्मकस्य। यः सन्निपातप्रभवोऽतिघोरः सर्वैः समस्तैः स च हेतुभिः स्यात्। सर्वाणि रूपाणि बिभर्ति तादृग्विरुद्धभैषज्यविधिर्विवर्जः। देवर्षिगन्धर्वपिशाचयक्षरक्षः पितॄणामभिधर्षणानि। आगन्तुहेतुर्नियमव्रतादि मिथ्याकृतं कर्म च पूर्वदेहे। अमर्त्यवाग्विक्रमवीर्यचेष्टो ज्ञानादिविज्ञानबलादिभिर्यः। उन्मादकालो नियतश्च यस्य भूतोत्थमुन्मादमुदाहरेत्तम्। अदूषयन्तः पुरुषस्य देहं देवादयः स्वैस्तु गुणप्रभावैः। विशन्त्यदृश्यास्तरसा यथैव छायातपौ दर्पणसूर्यकान्तौ। आघातकालो हि स पूर्वरूपः प्रोक्तो निदानेऽथ सुरादिभिश्च। उन्मादरूपाणि पृथङ् निबोध कालै च गम्यान् पुरुषांश्च तेषाम्। तद्यथा सौम्यदृष्टिं गम्भीरमदृश्यमकोपनमस्वप्नभोजनाभिलाषिणम् अल्पस्वेदमूत्रपुरीशवातं
शुभगन्धं फुल्लपद्मवदनमिति देवोन्मत्तं विद्यात्। गुरुवृद्धसिद्धर्षीणामभिशापाभिचाराभिध्यानानुरूप चेष्टाहारव्याहारं तैरुन्मत्तं विद्यात्। अप्रसन्नदृष्टिमपश्यन्तं निद्रालुं प्रतिहतवाचमनन्नाभिलाषमरोचकाविपाकपरीतं च पितृभिरुन्मत्तं विद्यात्। चण्डं साहसिकं तीक्ष्णं गम्भीरमदृश्यं मुखवाद्यनृत्यगीतान्नपानस्नानमाल्यधूपगन्धरतिं रक्तवस्त्रबलिकर्महास्यकथानुयोगप्रियं शुभगन्धं च गन्धर्वोन्मत्तं विद्यात्। असकृत्स्वप्नरोदनहास्यं नृत्यगीतवाद्यपाठकथान्नपानस्नानमाल्यधूपगन्धरतिं रक्तविप्लुताक्षं द्विजातिवैद्यपरिवादिनं रहस्यभाषिणै च यक्षोन्मत्तं विद्यात्। नष्टनिद्रमन्नपानद्वेषिणमनाहारमप्यतिबलिनं शस्त्रशोणितमांसरक्तमाल्याभिलाषिणं सन्तर्जकै च राक्षसोन्मत्तं विद्यात्। प्रहासनृत्यप्रधानं देवविप्रवैद्यद्वेषावज्ञाभिः स्तुतिवेदमन्त्रशास्त्रोदाहरणैः काष्ठादिभिरात्मपीडनेन च ब्रह्मराक्षसोन्मत्तं विद्यात्। अस्वस्थचित्तं स्थानमलभमानं नृत्यगीतहासिनं बद्धाबद्धप्रलापिनं शङ्करकूटमलिनरथ्याचेलतृणाश्मकाष्ठाधिरोहणरतिं भिन्नरूक्षस्वरं नग्नं विधावन्तं नैकत्र तिष्ठन्तं दुःखान्यावेदयन्तं नष्टस्मृतिं च पिशाचोन्मत्तं विद्यात्। तत्र चौक्षाचारं तपः स्वाध्यायकोविदं नरं प्रायः शुक्लप्रतिपदि त्रयोदश्यां च छिद्रमवेक्ष्याभिदर्शयन्ति देवाः। स्नानशुचिविविक्तसेविनं धर्मशास्त्रश्रुतिवाक्यकुशलं प्रायः षष्ठ्यां नवम्यां चर्षयः। मातृपितृगुरुवृद्धसिद्धाचार्योपसेविनं प्रायो दशम्याममावास्यायां च पितरः। गन्धर्वाः स्तुतिगीतवादित्ररतिं परदारगन्धमाल्यप्रियं चौक्षाचारं प्रायो द्वादश्यां चतुर्दश्यां च। सत्त्वबलरूपगर्वशौर्ययुक्तं माल्यानुलेपनहास्यप्रियमतिवाक्करणं प्रायः शुक्लैकादश्यां सप्तम्यां च यक्षाः। स्वाध्यायतपोनियमोपवासब्रह्मचर्य देवयति गुरुपूजारतिं भ्रष्टशौचं ब्राह्मणमब्राह्मणं वा ब्राह्मणवादिनं शूरमानिनं देवागारसलिलक्रीडनरतिं प्रायः शुक्लपञ्चम्यां पूर्णचन्द्रदर्शने च ब्रह्मराक्षसाः। रक्षः पिशाचास्तु हीनसत्त्वं पिशुनं स्त्रैणल्लुब्धं शठं प्रायो द्वितीया तृतीयाष्टमीषु इति अपरिसङ्ख्येयानां ग्रहाणाम् आविष्कृततमा हि अष्टावेते व्याख्याताः। सर्वेष्वपि तु खल्वेषु यो हस्तावुद्यम्य रोषसंरम्भान् निःशङ्कमन्येष्वात्मनि वा निपातयेत् स हि असाध्यो ज्ञेयः। तथा यः साश्रुनेत्रो मेढ्रप्रवृत्तरक्तः क्षतजिह्वः प्रसृतनासिकश्छिद्यमानचर्माप्रतिहन्यमानवाणिः सततं विकूजन् दुर्वर्णस्तृषार्तः पूतिगन्धश्च स हिंसार्थिनोन्मत्तो ज्ञेयः तं परिवर्जयेत्। रत्यर्चना कामोन्मादिनौ तु भिषगभिप्रायाचाराभ्यां बुद्ध्वा तदङ्गोपहारबलिमिश्रेण मन्त्रभैषज्यविधिनोपक्रमेत्। तत्र द्वयोरपि निजागन्तुनिमित्तयोरुन्मादयोः
समासविस्तराभ्यां भेषजविधिमनुव्याख्यास्यामः। उन्मादे वातजे पूर्वं स्नेहपानं विशेषवित् कुर्यादावृतमार्गे तु सस्नेहं मृदुशोधनं। कफपित्तोद्भवेऽप्यादौ वमनं सविरेचनं। स्निग्धस्विन्नस्य कर्तव्यं शुद्धे संसर्जनक्रमः। निरूहं स्नेहबस्ती च शिरसश्च विरेचनं। ततः कुर्याद्यथा दोषं तेषां भूयस्त्वमाचरेत्। हृदिन्द्रियशिरः कोष्ठे संशुद्धे वमनादिभिः मनःप्रसादमाप्नोति स्मृतिं संज्ञाय च विन्दति। शुद्धस्याचारविभ्रंशे तीक्ष्णन्नावनमैजनं ताडनै च मनोबुद्धिदेहसंवेजनं हितम्। यः सक्तो विनये पट्टैः संयम्य सुदृढैः सुखैः अपेतलोहकाष्ठाद्ये संरोध्यश्च तमो गृहे। तर्जनं त्रासनं दानं हर्षणं सान्त्वनं भयं विस्मयो विस्मृतेर्हेतोर्नयन्ति प्रकृतिं मनः। प्रदेहोत्सादनाभ्यङ्गधूमाः पानै च सर्पिषः प्रयोक्तव्यं मनोबुद्धिस्मृतिसंज्ञाप्रबोधनम्। सर्पिः पानादिरागन्तोर्मन्त्रादिश्चेष्यते विधिः। अतः सिद्धतमान् योगान् शृणोन्मादविनाशनान्। हिङ्गुसौवर्चलव्योषैर्द्विपलांशैर्घृताढकं चतुर्गुणे गवां मूत्रे सिद्धमुन्मादनाशनम्। विशाला त्रिफला कौन्ती देवदार्वेलवालुकं स्थिरानतं रजन्यौ द्वे सारिवे द्वे प्रियङ्गुका। नीलोत्पलैलामैजिष्ठा दन्तीदाडिमकेशरं तालीशपत्रं बृहती मालत्याः कुसुमन्नवम्। विडङ्गं पृश्निपर्णी च कुष्ठै चन्दनपद्मकौ अष्टाविंशतिभिः कल्कैरेतैरक्षसमन्वितैः। चतुर्गुणे जले सम्यक् घृतप्रस्थं विपाचयेत्। अपस्मारे ज्वरे कासे शोषे मन्दे नले क्षये। वातरक्ते प्रतिश्याये तृतीयकचतुर्थके छर्द्यर्शो मूत्रकृच्छ्रेषु विसर्पोपहतेषु च। कण्डूपाण्ड्वामयोन्मादविषमेहगदेषु च भूतोपहतचित्तानां गद्गदानामचेतसाम्। शस्तं स्त्रीणां च वन्ध्यानां धन्यमायुर्बलप्रदम्। अलक्ष्मीपापरक्षोघ्नं सर्वग्रहविनाशनम्। कल्याणकमिदं सर्पिः श्रेष्ठं पुंसवनेषु च इति कल्याणकं घृतम्। एभ्य एव स्थिरादीनि जले पक्त्वैकविंशतिं। रसे तस्मिन् पचेत्सर्पिर्गृष्टिक्षीरे चतुर्गुणे। वीरार्द्रमाशकाकोली स्वयं गुप्तर्षभर्धिभिः। मेदया च समैः कल्कैस्तत्स्यात् कल्याणकं महत्। प्रूहणीयं विशेषेण सन्निपातहरं परम् इति महाकल्याणकं घृतम्। जटिलां पूतनां केशीं चारटीं मर्कटीं वचां त्रायमाणां जयां वीरां चोरकं कटुरोहिणीम्। वयस्थां शूकरीं छत्रामतिच्छत्रां पलङ्कषां महापुरुषदन्तां च कायस्थान्नाकुलीद्वयम्। कटम्भरां वृष्टिकालीं स्थिरां चाहृत्य तैर्घृतं सिद्धं चातुर्थकोन्मादग्रहापस्मारनाशनम्। महापैशाचिकं नाम घृतमेतद्यथामृतं बुद्धिस्मृतिकरै चैव बालानां चाङ्गवर्धनम् इति महापैशाचिकं घृतम्। लशुनानां शतंत्रिंशदभयास्त्र्यूषणात्पलं गवां चर्ममसी प्रस्थो द्व्याढकं क्षीरमूत्रयोः। पुराणसर्पिषः प्रस्थ एभिः सिद्धं प्रयोजयेत्।
हिङ्गुचूर्णफलं शीते दत्त्वा च मधुमाणिकाम् तद्दोषागन्तु सम्भूतान् उन्मादान् विषमज्वरान् अपस्मारांश्च हन्त्याशु पानाभ्यञ्जननावनैः इति लशुनाद्यं घृतम्। लशुनस्याविनष्टस्य तुलार्धं निस्तुषीकृतं तदर्धं दशमूलस्य द्व्याढके पां विपाचयेत्। पादशेषे घृतप्रस्थं लशुनस्य रसं तथा कोलमूलकवृक्षाम्लमातुलुङ्गार्द्रकैः रसैः दाडिमाम्बुसुरामस्तु काञ्जिकाम्लैस्तदर्धिकैः साधयेत् त्रिफला दारु लवणव्योषदीप्यकैः यवानीचव्यहिङ्ग्वम्लवेतसैश्च फलार्धिकैः सिद्धमेतत् पिबेच्छूलगुल्मार्शो जठरापहम्। ब्रध्नपाण्ड्वामयप्लीह योनिदोषज्वरकृमीन् वातश्लेष्मामयान् सर्वान् उन्मादांश्चापकर्षति इत्यपरं लशुनाद्यं घृतम्। हिङ्गुना हिङ्गुपर्ण्या च सकायस्थवयस्थया सिद्धं सर्पिर्हितं तद्वद्वयस्था हिङ्गुचोरकैः केवलं सिद्धमेभिर्वा पुराणं पाययेद्घृतं पाययित्वोत्तमां मात्रां श्वभ्रे रुन्ध्याद्गृहेऽपि वा। विशेषतः पुराणै च घृतं तं पाययेद्भिषक् त्रिदोषघ्नं पवित्रत्वाद्विशेषाद् ग्रहनाशनम्। गुणकर्माधिकं पानादास्वादात् कटुतिक्तकम् उग्रगन्धं पुराणं स्यात् दशवर्षस्थितं घृतम्। लाक्षारसनिभं शीतं तद्धि सर्वग्रहापहं मेध्यं विरेचनेष्वग्र्यं प्रपुराणमतः परम्। नासाध्यं नाम तस्यास्ति यत् स्याद्वर्षशतस्थितं दृष्टं स्पृष्टमथाघ्रातं तद्धि सर्वग्रहापहम्। अपस्मारग्रहोन्मादवतां शस्तं विशेषतः एतानौषधयोगान् वा विधेयत्वमगच्छति ऐजनोत्सादनालेपनावनादिषु योजयेत्। शिरीषो मधुकं हिङ्गु लशुनं तगरं वचा कुष्ठै च बस्तमूत्रेण पिष्टं स्यान्नावनायजनं तद्वद्व्योषं हरिद्रे द्वे मयिजिष्ठा हिङ्गुसर्षपाः। शिरीषबीजै चोन्मादग्रहापस्मारनाशनं पिष्ट्वा तुल्यमपामार्गं हिङ्ग्वालं हिङ्गुपत्रिकाम्। वर्तिः स्यान्मरिचार्धांशा पित्ताभ्यां गोश्रुगालयोः तयाञ्जयेदपस्मार भूतोन्मादज्वरार्दितान्। भूतार्तान् अमरार्तांश्च नरांश्चैव दृगामये मरीचै चातपे मांसं सपित्तं स्थितमैजनम्। वैकृतं पश्यतः कार्यं दोषभूतहतस्मृतेः सिद्धार्थको वचा हिङ्गु करैजो देवदारु च मयिजिष्ठा त्रिफला श्वेता कटभीत्वक्कटुत्रिकं समांशानि प्रियङ्गुश्च शिरीषो रजनीद्वयम्। बस्तमूत्रेण पिष्टोऽयमगदः पानमैजनं नस्यमालेपनै चैव स्नानमुद्वर्तनं तथा। अपस्मारविषोन्मादकृत्या लक्ष्मीज्वरापहः भूतेभ्यश्च भयं हन्ति राजद्वारे च शस्यते। सर्पिरेतेन सिद्धं वा सगोमूत्रं तदर्थकृत् प्रसेके पीनसे गन्धैर्धूमवर्तिं कृतां पिबेत्। वैरेचनिकधूमोक्तैः श्वेताद्यैर्वा सहिङ्गुभिः शल्लकोलूकमार्जारजम्बूकवृकबस्तजैः मूत्रपित्तशकृल्लोमनखैश्चर्मभिरेव च सेकाञ्जनं प्रधमनं नस्यन् धूमै च कारयेत्। वातश्लेष्मात्मके प्रायः
पैत्तिके तु प्रशस्यते। तिक्तकै जीवनीयै च सर्पिः स्नेहश्च मिश्रकः। शीतानि चान्नपानानि मधुराणि मृदूनि च शङ्खकेशान्तसन्धौ वा मोक्षयेज्ञो भिषक्शिराम्। उन्मादे विषमे चैव ज्वरेऽपस्मार एव च घृतमांसवितृप्तं वा निवाते स्थापयेत् सुखं त्यक्त्वा मतिस्मृतिभ्रंशं संज्ञान् लब्ध्वा प्रमुच्यते। आश्वासयेत् सुहृद्वा तं वाक्यैर्धर्मार्थसंहितैः ब्रूयादिष्टविनाशं वा दर्शयेदद्भुतानि वा। बद्धं सर्षपतैलाक्तन्यसेद्वोत्तानमातपे कपिकच्छ्वाथवा तप्तैर्लोहतैलजलैः स्पृशेत्। कशाभिस्ताडयित्वा वा सुबद्धं विजने गृहे रुन्ध्याच्चेतो हि विभ्रान्तं व्रजत्यस्य तथा शमम्। सर्पेणोद्धृतदंष्ट्रेण दान्तैः सिंहैर्गजैश्च तं त्रासयेच्छस्त्रहस्तैर्वा तस्करैः शत्रुभिस्तथा। अथवा राजपुरुषा बहिर्नीत्वा सुसंयतं त्रासयेयुर्वधेनैनं तर्जयन्तो नृपाज्ञया। देहदुःखभयेभ्यो हि परं प्राणभयं स्मृतं तेन याति शमं तस्य सर्वतो विप्लुतं मनः। इष्टद्रव्यविनाशात्तु मनो यस्योपहन्यते तस्य तत्सदृशप्राप्तिसान्त्वाश्वासैः शमं नयेत्। कामशोकभयक्रोधहर्षेर्षालोभसम्भवान् परस्परप्रतिद्वन्द्वैरेभिरेव शमं नयेत्। बुद्ध्वा देशं वयः सात्म्यं दोषं कालं बलाबले चिकित्सितमिदं कुर्यादुन्मादे भूतदोषजे। देवर्षिपितृगन्धर्वैरुन्मत्तस्य तु बुद्धिमान् वर्जयेदैजनादीनि तीक्ष्णानि क्रूरकर्म च। सर्पिष्पानादि तस्येह मृदुभैषज्यमाचरेत् पूजां बल्युपहारांश्च मन्त्राञ्जनविधींस्तथा। शान्तिकर्मेष्टिहोमांश्च जपस्वस्त्ययनानि च वेदोक्तान् नियमांश्चापि प्रायश्चित्तानि चाचरेत्। भूतानामधिपं देवमीश्वरै जगतः प्रभुं पूजयन् प्रयतो नित्यं जयत्युन्मादजं भयम्। रुद्रस्य प्रमथा नाम गणा लोके चरन्ति ये तेषां पूजां च कुर्वाण उन्मादेभ्यः प्रमुच्यते। बलिभिर्मङ्गलैर्होमैरोषध्यगदधारणैः सत्याचारतपोज्ञानप्रदाननियमव्रतैः देवगोब्राह्मणानां च गुरूणां पूजनेन च आगन्तुः प्रशमं याति सिद्धैर्मन्त्रौषधैस्तथा। यच्चोपदेक्ष्यते किञ्चिदपस्मारचिकित्सिते उन्मादे तच्च कर्तव्यं सामान्याद्धेतुदूष्ययोः। निवृत्तामिषमद्यो यो हिताशी प्रयतः शुचिः निजागन्तुभिरुन्मादैः सत्त्ववान् न स युज्यते। प्रसादश्चेन्द्रियार्थानां बुद्ध्यात्ममनसां तथा धातूनां प्रकृतिस्थत्वं विगतोन्मादलक्षणम्। तत्र श्लोकः उन्मादानां समुत्थानलक्षणं सचिकित्सितं निजागन्तुनिमित्तानामुक्तवान् भिषगुत्तमः। इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते अप्राप्ते दृढबलपूरिते चिकित्सास्थाने उन्मादचिकित्सितं नाम 9मोऽध्यायः।